श्रीराजश्यामला देवतायै नमो नमः। आद्यस्नानम् ओं शुक्रमसिज्योतिरसि तेजोऽसि देवोऽवस्थितोत्पुरात्पच्छिद्रेण पवित्रेण नमसो सूर्यस्य रश्मिभिः। श्रीराजश्यामला देवतायै नमः। आद्येन स्नपयामि ततः शुद्धोदकम् ओं आपोहिष्ठामयोभवस्तान ऊर्जे दधातना महेरणाय दक्षते यो वः शिवतमोरसस्तस्य भाजगदेहनः उशतीरिव मातरः तस्मारङ्गमामहो यस्यक्षदाय जन्मधाम् आपो जनयधाचनः। श्रीराजश्यामला देवतायै नमः। मधुना स्नानम् ओं मधुवातारुताजते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगं व्रतः मधुद्यौरस्तु नः पिता मधु नमस्तेभ्याय सूर्याय नमः पार्याय वार्याय नमः प्रदनाय चोत्तरणाय च नमः आधार्याय च आद्याय च नमः षष्ट्याय च भेन्याय च नमः सिकत्याय च प्रभाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किपुंसिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तते च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमो दय्याय च नमः। ओं यश्चन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपायाम् ओं मेधा देवी दुषमाना नागाद्विश्वाची भद्रासु मनस्यमाना त्वया दुष्टानुदमाना दुरुक्तान् बृहद्वधेम विदधे सुवीराः त्वया दुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया दुष्टश्चित्